अष्टादशोपानादिष्टदेवताभ्यो नमः। कमलानसम्भवं शशिवा देवा प्रमुखैकलः बृन्दाकरा बृन्दिवाम्यः संदिग्धा देवी चरणारविन्दम्। ॐ श्री मुकुन्दायै नमः। आवाहयामि स्थापयामि पूजयामि। प्रथमसोपानादिष्टदेवताभ्यो नमः। रुद्रं पाशोपदीं स्थानं नीताकण्ठामुमापदीं नमामि शिरसां देवीं द्वितीयसोपानस्वरूपां। द्वितीयसोपानादिष्टदेवताभ्यो नमः स्थापयामि पूजयामि। मेघस्यामं प्रीतिकौशवानं श्रीवक्षसां कौस्तवाननं पुण्यवेदं पुण्डरीकायदाक्षं विष्णुं वन्दे सर्वलोकैकनाथम्। तृतीयसोपानादिष्टदेवताभ्यो नमः। आवाहयामि स्थापयामि पूजयामि। ॐ नमः प्राणायां शुद्धो ज्ञानमूर्ते निर्मलाय प्राशास्ताः दक्षिणामूर्ते